श्रीयंत्रोद्धारको नमस्तोत्रं व्यासतीर्थविरचितं नमामि दूतं रामस्य सुगतं च सुरद्रुमं पीनवृत्तमहाबाहुं सर्वशत्रुनिवारणं नानारत्नसमायुक्तकुण्डलादिविभूषितं सर्वदा भीष्टदातारं सदा वैद्रवमाहवे वासिनं चक्रतीर्थस्य दक्षिणस्थगिरौ सदा तुङ्गाम्भोरितरङ्गस्य वातेन परिशोभिते नानादेशागतैः सद्भिः सेव्यमानं नृपोत्तमैः धूपदीपादिनैवेद्यः पञ्चकातैः च शक्तितः भजामि श्रीहनुमन्तं हेमकान्ति समप्रभं व्यासतीर्थयतीन्द्रेण पूजितं प्रणिधानतः त्रिवारं यः पठे नित्यं स्तोत्रं भक्त्या द्विजोत्तमः वाञ्छितं लभते भीष्टं शन्यासाभ्यान्तरे खलु पुत्रार्थी लभते पुत्रं यशोर्थी लभते यशः विद्यार्थी लभते विद्यां धनार्थी लभते धनं सर्वथा मास्तु संदेहो हरि साक्षी जगत्पतिः यः करोत्यत्र संदेहं स याति नरकं ध्रुवम् इति श्रीव्यासतीर्थविरचितं हनुमस्तोत्रं सम्पूर्णं मुख्यप्राणगोविन्द गोविन्द।